गर्नुपर्छ। पर्दैन होला नि त। खुलानी पानी छर्किदिनु होला कि के हो? देखियो क्या। लाउँदै लाउँदै त्यसमा होइन, त्यसमा बाहिर अझै बाहिर राखेर यसो हात लाइँदै हिँड्दै हामीलाई पनि माग्नु न, हामीलाई पनि दिनु अलिकति राख्नु। पहिला आउनु हो, पकाइदिन्छु राख्नु। हाल्नुभयो आयो, दामी आयो फोटो, दामी। अगाडिको हजुर अलिकति यता बस्नुहोस्, यहाँबाट हजुरहरूले अलिकति छोडिदिनुहोस्, अलिकति साइड राखिदिनुहोस्, मलाई हेर्न दिनुहोस् यहाँ पहिले। भाइ उता नजा, यहाँ बोल भाइ, यहाँ बस। मेरो भाइ कता के भयो? भएन, ए लामो बनाउँदैछ, ए लु अझै बनाउनु भयो। पवित्र छैन हौ यहाँ, पवित्र लाउनु पर्ने। ए नयाँ आइडिया। पूजा गर्दा घाँस पो लाउँदैन। त्यस्तो हुँदैन, एउटा लामो परतिर छ, एउटा दिनु त यहाँ मलाई। थाहा छैन तपाईँलाई, थाहा छ। होइन औँठी पनि हेर्नुहुन्छ। आजै लगाइदिउँ भाउ बढ्यो नि। बोल्नु हुँदैन है। सिकारु सिकारु नै हो म पनि, मनका चाहना इच्छाहरू मलाई यो पनि भन्नुपर्छ है। अडाउनु न, नबोल्नु नबोल्नु। ल कहाँ चढ्नु भएको? अलि यता भएन भएन, निकै बेर बस्नुपर्छ, त्यसरी हुँदैन। यता पछाडि आउनु न, यता पछाडि आउनु न, यहाँ टाइम लाग्छ नि त, यता यता आउनु। काकी नजान्नु न, ती पर नआइज भन्नु। अब हेर्नुहोस्, शान्त है, शान्त शान्त। तपाईँहरूले लिएको कुशमा सम्पूर्ण दुईटै आँखाको ज्योति त्यहाँ पुगोस्, अन्त काहीँ ध्यान नदिनुहोस्। जबसम्म छोडिदिनु भन्दिनँ मैले तबसम्म शिरलाई यताउता पनि नहिलाउनुहोस्। हाम्रो लक्ष्य जसरी एकत्रित हुनुपर्छ त्यसै गरी लक्ष्य भड्किनु हुँदैन, त्यसै गरी। ओम तत्सत् ओम तत्सत् ओम तत्सत् ओम विष्णु ओम विष्णु ओम विष्णु। पूर्व संकल्प सिद्धिरस्त्वाद्यः कौशिक गोत्रोत्पन्नानां त्रिप्रवरान्तानां माध्यन्तीय शाखान्तर्गत धनुर्वेदाध्यायेन मीनराशि शरीरस्य दानबहादुरवर्मस्य भार्या राधिका नामी देवी सज्येष्ठपुत्रः अस्माकं ज्येष्ठपुत्रस्य गृहे ज्येष्ठपुत्रः कौशिकगोत्रोत्पन्नानां त्रिप्रवरान्तानां द्रोणबहादुर सपत्नी धर्माय स मध्यमपुत्र नारायण बहादुर सभार्या सपुत्र वधु समध्यम पुत्र वधु धनमाया नामी देवी सकनिष्ठ पुत्र शिवकुमार स कनिष्ठ पुत्र वधु रेणुका नामी देवी तथा च सभ्रातपत्नी पद्म कुमारी स द्वितीय भ्रातपत्नी पद्म कुमारी नामी देवी तथा च सकल पौत्रान् सकल पौत्रीं गोविन्द रोजसी तथा च खड्ग बहादुर वर्मा सभार्या सभ्राता खड्गबहादुर वर्मा सभार्या सहित सभ्रातृक सहित ज्येष्ठ क्रमागत अनुसार कनिष्ठ पर्यन्तम सभ्रातृक सहित सभ्रातपत्नी सकल पुत्रान् सकल पुत्रीन् सकल पौत्रान् सकल पौत्रीन् सभगिन्यादि सभागिनेय सजामाता अखिल कुल कुटुम्बादि बन्धुवर्गादि हेतु हम श्रुति स्मृति पुराणोक्त फल प्राप्त्यर्थं मम कुले सकल परिवारादीनां जन्म जन्मान्तरात् इह जन्मनि एतावत् कालपर्यन्तं सञ्चितानां लघु गुरु स्थूल सूक्ष्म पापरूपाणां मातृ पितृ तिरस्कार स्त्री पुरुष प्रीति भेदन अगम्य गमन अवाच्य वाचन अलेय लेयन अपेय पान अस्पृश्य स्पर्शन अभोज्य भोजन अयाज्य याजन अगम्य गमन रूपाणां पंक्ति भेदकरण भ्रूण हिंसा बाल हिंसा गौ हिंसा ब्राह्मण हिंसा वेद हिंसा गुरु हिंसा अनेक हिंसोद्भूतानां शौच त्याग सन्ध्या त्याग उपासना त्याग बलिर्वैश्वदेव त्याग नित्य देव पूजन त्याग पितृ यज्ञ त्याग स्वग्राम त्याग स्वगोत्र त्याग स्वधर्म त्याग स्वकुल त्याग सदाचार त्याग अनुशासन त्याग शील त्याग रूपाणां निषिद्ध आचरण कुग्रामवास परद्रोह गुरुद्रोह पितृद्रोह मातृद्रोह भ्रातृद्रोह पतिद्रोह पत्नीद्रोह पितामहादिद्रोह मातामहादिद्रोह ब्राह्मणद्रोह वेदद्रोह दुर्जन संसर्ग आत्मस्तुतिरूपाणां जन्म जन्मान्तरात् इह जन्मनि एतावत् कालपर्यन्तं। सञ्चितानां लघु गुरु स्थूल सूक्ष्माणां सकल पापानां समाप्तिकरण पूर्वकं सर्व प्रायश्चित स्वरूपं सकल पाप प्रक्षालनार्थं तथा च मम कुले कौशिक गोत्रोत्पन्नानां ज्ञात ज्ञात अपगतिगतानां 21 सकल कुल पितॄणां शास्त्रोक्त दुर्मरण दोषरूपाणां श्रृंगी दंष्टि नक्ति शस्त्रघात विषभक्षण सर्पमारित चौरमारित म्लेच्छादिमारित पापानुपोषित अष्टशल्यमरण वृक्ष आरोहण बन्दी ग्रहण पाशमरण विसूचिका भूतसागरी इत्यादि ग्रह क्रिया शकटादि हत पर्वत आरोहणादि विकल चित्त ब्रह्म विद्युत्यात्त पाषाण हत कुष्ठ व्याधि मरण महारोग प्रपीडित मरण रूपाणां शास्त्रोक्त दुर्मरण दोषाण मध्ये संभावित सकल दोष परिहारार्थं कुगति निवारणार्थं प्रेतत्व विमुक्ति पूर्वक उत्तम उत्तम लोक फल प्राप्त्यर्थं तथा च सकल पितॄणां अक्षय गति मुक्ति प्राप्ति द्वारा मम कुले सकल परिवारादीनां विविध लिप्त श्राप रूपाणां देव यक्ष रक्ष गन्धर्व किन्नर सहित नाग पितृ मानव जलचरादि जन्तु श्राप फलचरादि जन्तु श्राप कीट पतङ्ग वृक्षलता गुल्मादि श्राप सरीसृपादि श्राप विविध श्राप देव पितृ श्राप तथा जलचरादि जन्तु श्राप फलचरादि जन्तु श्राप कीट पतङ्ग वृक्षलता गुल्मादि सरीसृपादि श्राप विविध लिप्त श्राप विमोचनार्थं तथा च स्वकुल परिवारादीनां देव आशीर्वाद कुल आशीर्वाद पितृ आशीर्वाद आनी मानी संस्था आद्याशक्ति इष्ट देवी भगवती माता पार्थिवा भगवती आशीर्वाद प्राप्तिद्वारा सकुल परिवारादीनां सत् आयु सत् ऐश्वर्य सत् विद्या सत् बुद्धि प्राप्त्यर्थं यात्रे सफलार्थं युद्धे विजयार्थं अध्ययने सफलार्थं व्यापारे अभिवृद्ध्यर्थं समस्त मन अभिलषित कामना झटिति संसिद्ध्यर्थं सकल क्रूर ग्रह जनित अरिष्ट ग्रह सकल क्रूर ग्रह जनित सकल क्रूर ग्रहान्तराले सकल पाप ग्रहान्तराले सकल ग्रह सम्भूत निर्मित समस्त कुयोग निवारणार्थं शरीर व्यवहारे च निर्मित समस्त कुयोग निवारणार्थं सकल अरिष्टता उपशमन पूर्वकं नवग्रह अनुकूलता सिद्धिद्वारा शुभफलप्राप्त्यर्थं तथा च इह नूतन गृहमण्डले गृह निर्माणात् आरभ्य भूमि उत्खननात् आरभ्य गृह सुसम्पन्न पर्यन्तं भूमि उत्खनन वृक्ष छेदन विविध जीव हिंसा जनित घन शङ्कादि अवघातादि दश दोष अष्ट शल्य दोष चतुष्षष्टि दोष परिहार पूर्वकं गृहमण्डल वास्तु दोष शमन पूर्वकं गृहमण्डल वास्तु शान्ति परिसमाप्ति निर्विघ्नता परिसमाप्त्यर्थं तथा च निर्विघ्नता परिसमाप्त्यर्थं तथा च आद्याशक्ति पराम्बा भगवती जगज्जननी शक्ति स्वरूपिणी श्री महाकाली महालक्ष्मी महासरस्वती भगवती आशीर्वाद प्राप्ति द्वारा श्री कृष्णवाङ्मय प्रतिमूर्ति श्रीमद् भागवत कृपा प्रसाद सिद्धि द्वारा पूर्व संभाषित सकल भाकल्यादि परिपूर्णार्थम अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्मी चिरकाल पर्यन्त संरक्षणार्थं गृहमण्डल परिसरे भूतबाधा प्रेतबाधा पिशाचबाधा ब्रह्मराक्षसबाधा शाकिनीबाधा डाकिनीबाधा परिवेतालादिबाधा सिंहबाधा सर्पबाधा गजबाधा चौरबाधा राजबाधा शत्रुबाधा ग्रहबाधा सर्पबाधा समस्त बाधा निवारणार्थं पूर्वदिनात् आरभ्य नवमदिनपर्यन्तं श्रीमद्देवी महायज्ञ अंग अंतर्गत अंग स्वरूपम इमां कार्पास इमां तिल तैलाक्तां कार्पास सपाद सभा लाग्छ नि भन्दा माथि भन्नु न सपाद कार्पास लक्ष्य वर्तिकां प्रज्वलन करिष्यमा कर्मणि निर्विघ्नता परिसमाप्त्यर्थं तथा च नारी पक्षे तथा च श्रुति स्मृति पुराणोक्त फल प्राप्त्यर्थं नारी पक्षे तथा च नारी ओम अम्बे अम्बे बालिका नमः हरि ओम ओम गं गणपतये नमः आवाहयामि स्थापयामि पूजयामि नमस्करोमि सर्वरङ्गवदराभ्ये गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। अनेन सांकल्पिकेन विधिनां संक्षिप्त स्वरूपेण पूजन कृतेन देशकाल व्यवहारवशेन सांकल्पिकेन विधिनां पूजन कृतेन गणपति प्रियतां नमः। अब फेरि त्यो कलशको मुखमा पूजा गरिरहनु। ओम गणपत्यादि गणपत्यान्त समस्त देवताभ्यो नमो नमः। हरि ओम। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। हरि ओम गणनात्वा गणपतिं हवामहे प्रियनात्वा प्रियपतिं हवामहे निधिनात्वा निधिपतिं हवामहे वज्रं आहमदानि गरुडमा त्वमजाति गरुडाम। ओम गं गणपताय हरि ओम गणपतये नमो नमः। हरि ओम वनस्पति विभंगै भूयासां तथापतरणः सुवीरः गौरीः सन्नद्ध असिविरशास्त्रिदेवतानि वनस्पत्यन्त देवताभ्यो नमो नमः। आफ्ना इष्ट देवता कुल देवतालाई पनि हाम्रो यो महायज्ञमा भाग लिन आइदिनुहोस्। तपाईहरूलाई पनि स्वागत छ, हामीले सम्झेका छौँ भनिदिनुहोस्। हरि ओम महाकुलायने गतवती पुरन्दे जोने देवसदने पृथिव्या अभितारुजा वसवोक्रणन्ति न ब्रह्म वेदे भगायासिन धर्म साधयतम्यत। ओम कौशिक गोत्रस्य कुलदेवाय नमः। ओम इष्टो भृगुराश्रेदावसमितस्य नैष्टस्य पितस्य द्रविडागमे। ओम इष्टदेवी माता प्रसवराख्यै नमः। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। हरि ओम महावास्तुस्पति प्रतिदाय स्नानः स्वादिष्टो भवानः यत्त्वमहे प्रतितन्वजुहस्वसन्नो भगवति पते संसत्स्वति। ओम गृहमण्डल श्रीधरख्याति ब्रह्मपर्यन्त वास्तुपुरुषाय नमो नमः। हरि ओम आप्यायत भम्य इंद्राय भागं प्रजापतिरनमीव आत्मामावस्तेन ईशतमागतम् सोद्रव असंगोपतो स्यातव पाहि। ओम कौशिकगोत्रस्य स्थानिमानि समस्त कुलदेवताभ्यो यद्यद्देवी देवता तत्तत् समस्त देवी देवताभ्यो नमो नमः। हरि ओम ब्रह्मणे नमः। ओम ब्रह्मज्ञानां पुरसागुरि श्रीमतः सुरतोविन आवाहनोन्याहुमाशरिष्टाः सतसयोनिम सतसविवः। ओम ब्रह्मणे नमः। ओम सावित्री सहिताय ब्रह्मणे नमः। ओम हंसाय नमः। सर्वराजमुदरार्थे गन्धाक्षर पुष्पाणि समर्पयामि नमस्करोमि। हरि ओम विष्णुराराटमसि विष्णोः प्रेतो विष्णोः सूरस्य विष्णोः ध्रुवस्य वैष्णवस्य विष्णवे त्वा। ओम लक्ष्मी सहिताय श्री नारायणाय नमो नमः। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। ओम गरुडाय नमो नमः। ओम पक्षिराजाय नमः। ओम विष्णुवाहनाय नमः। सर्वराजोदरार्थे गन्धाक्षरपुष्पाणि समर्पयामि नमस्करोमि। हरि ओम नमस्ते रुद्रमान्य बाहुतोदयकवे नमः। बाहुयामतवे नमः। ओम उमा सहिताय रुद्राय नमः। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। ओम वृषभवाहनाय नमः। ओम वृषभाय नमो नमः। ओम नन्दीश्वराय नमः। ओम सतंगाय साइलाय सवाहनाय सपरिकराय सपरिवाराय सर्वदिव्यमङ्गलविग्रहाय सर्वविशिष्टाय सपरिवाराय ओम समस्त आवाहित स्थापित पूजित समस्त देवी देवता भ्यो नमो नमः। ओम सदानेभ्यो साईभ्यो सवाहनेभ्यो सभरणेभ्यो सर्वदिव्यमङ्गलविग्रहेभ्यो सर्वविशिष्टेभ्यो सपरिवारेभ्यः ओम समस्त आवाहित स्थापित पूजित समस्त देवी देवताभ्यो नमो नमः। अब तिमीले यसो आफ्ना पितृहरूलाई सम्झिदिनुहोस्, यसो सम्मान मात्र गराउनुहोस्। हरि ओम। अब सम्पूर्ण पितृहरूलाई पनि हामी यो मङ्गल कर्ममा आह्वान गर्दछौँ भन्नुहोस्। हरि ओम। अत्र पितरो मा गए घरमा यथा भागमा बिगाए धम्मा। ओम अमी मदन्त पितरो यथा भागमा बिगाए गतः। ओम ईशान विष्णु कमला सन कार्तिकेय वन्य प्रयाग गणेश गणेश्वर महेन्द्र भवकाशपानं पादं नमामि सततं पितृमुक्ति हेतु पादं नमामि सततं मातृमुक्ति हेतु। ओम समस्त पितृभ्यो नमो नमः। ल अब यति भइसके गर्नु। हरि ओम। जे तिर्धाने प्रचरन्ति श्रीकालस्थानि खङ्गिणः ते घामो सहस्रयोजने वदन्वानि तन्मसि। ओम तीर्थाधिपति देवताभ्यो नमः। ओम जगज्ञाने जगरण्ये जद्धवायां जगिन्द्रे जगने शक्तिमावायुधां तदवः जजामहे स्वाहा। ओम सर्वेभ्यो देवेभ्यो नमो नमः। ओम सर्वाभ्यो शक्तिभ्यो नमो नमः। ओम एको देवः प्रतिसंसर्गः पूर्वः जातः सौगर्भ्यन्तः स एव जातः सदनित्यनाः पतन्ति गते सर्वतोमुखः। ओम सर्वेभ्यो देवेभ्यो नमो नमः। ओम सर्वाभ्यो शक्तिभ्यो नमो नमः। हरि ओम। अतल वितल सुतल तल तल धतल महातल पातल लोकानाम् उपरि भागे भूर्लोक भुवर्लोक स्वर्लोक महलोक जनलोक तपोलोक सत्यलोकाख्यः सप्तलोकानाम् अधभागे ब्रह्मादय सकल त्रयत्रिंशत् कोटि देवी देवताभ्यो नमो नमः। ओम शिवस्व। हरि ओम। रजत दीपाय नमो नमः। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। आवाहन आसनं समर्पयामि पादयो पाद्यजलं हस्तयोर् अर्घ्यं मुखे आचमनीयं पुनराचमनीयं। पञ्चामृतं शुद्धजलं नीलं सुचन्दनं सुअक्षतं सुपुष्पं धूपं दीपं नैवेद्यं वस्त्रं दक्षिणां समर्पयामि। सर्वराजोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। नमस्करोमि। ओम लक्ष्य सपाद कार्पास लक्ष्य वर्तिकां प्रज्वलनार्थे ओम आधारसत्ताय नमः। ओम रजतदीपाय नमो नमः। ओम श्रीमल्लक्ष्मी नारायण स्वरूपाय नमः। ओम तमोनाशिन्यै नमः। ओम तेजप्रदायिन्यै नमः। ओम रत्नेश्वर्यै नमः। हरि ओम रत्नेश्वर्यै नमो नमः। आवाहन आरभ्य शुद्धोदकजलपर्यन्तं समर्पयामि। सर्वानुग्रहार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। नमस्कार। अब त्यहाँ तिलले ती छेउमा तपाईँहरूले अहिले सबैले चाहिँ भरे लास्टमा गर्ने होइन, तिलले त्यहाँ यसो पूजा गरिदिनु हो। त्यही रजत दीपको बाहिरपट्टि लगेर ओम कालाय नमः, ओम विष्णुवे नमः, ओम वन्ये नमः, ओम प्रभये नमः, ओम दामोदराय नमः, ओम हराय नमः, ओम रुद्राय नमः, ओम शेषाय नमः, ओम जगद्व्यापिने नमः, ओम तेजोरूपिणे नमः, ओम निशाकराय नमः, ओम तेजोरूपिणे नमः, ओम फलाध्यक्षाय नमः, ओम विश्वरूपिणे नमः, ओम जगत्प्रभवे नमः, ओम स्वप्रकाशाय नमः, ओम स्वयं ज्योतिषे नमः, ओम तत्रजीवाय नमः, ओम जनाश्रयाय नमः, ओम परब्रह्मणे नमः, ओम धात्रे नमः, ओम विधात्रे नमः, ओम षष्ठे नमः, ओम प्रजापतये नमः, ओम परमेष्ठे नमः, ओम अग्निरूपाय नमः, ओम वेदसे नमः, ओम दामोदराय नमः, ओम पद्मनाभाय नमः, ओम हिरण्यगर्भाय नमः, ओम ब्रह्मणे नमः, ओम विष्णवे नमः। हरि ओम। सर्वराजोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि। नमस्करोमि। ओम ज्वालामालिन्यै नमः, ओम ज्योतिषरूपिण्यै नमः, ओम अज्ञाननाशिन्यै नमः, ओम मोहनाशिन्यै नमः, ओम तमोनाशिन्यै नमः, ओम विद्याप्रदायै नमः, ओम विष्णुप्रियायै नमः, ओम यज्ञपत्न्यै नमः, ओम लक्ष्मीशक्त्यै नमः, ओम सिद्धिदात्यै नमः, ओम कालाय नमः, ओम आरक्षितै नमो नमः। लु मन्त्र पढ्दा पढ्दै इन्दिरा ओ इन्दिरा कुर्सी न कुर्सी आजै सुरु मिल्दैन आमालाई बोक्नै मिल्दैन आमा अलिकति फोहोर यसरी पक्रिनु अब हामीले नि सेक्यो यहीँबाट।